श्रीनरसिंहकवचस्तोत्रम्। नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नरसिंहं देवेशं हेमसिंहासनस्थितं विवृताश्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिरूपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रियासुशोभितोरष्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाशसम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वाहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नरसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवाशफालं मे रक्षतु ध्वनिं। नरसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नरहरिमुनिवर्यस्तुतिप्रियः। नाशां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नरसिंहो रसनां मम। वक्त्रं पात्वयिन्दुवदनः सदा प्रह्लादवन्दितः। नरसिंह पातु मे कण्ठं स्कन्दौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नरसिंह पातु मे भुजौ। करौ मे देववरदो नरसिंह पातु सर्वदः। हृदयं योगी साध्याश्च निवासं पातु मे हरिः। मद्यं पातु हिरण्याक्षवक्षकुक्षिविदारणः। नाभिं मे पातु नरहरि स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयकट्यां यस्याशौ पातु मे कटिं। गुह्यं मे पातु गुह्यनां मन्त्राणां गुह्यरूपदृक्। ऊरु मनोभवः पातु जानुनी नररूपदृक्। जङ्गे पातु धराभरा हर्ता यो वसौ नरकेशरी। सुरराज्यप्रदः पातु पादौ मे नरहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वसस्तनुं। महोग्रपूर्वतः पातु महावीराग्रजो अग्निदः। महाविष्णु दक्षिणे तु महाज्वालस्तु नैरतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः। नरसिंह पातु ववव्यां सौम्यं भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायक। संसारभयदः पातु मृत्योर्मृत्युर्नरकेशरी। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हतन्तं दीपयन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं वरन्तं वीक्षन्तं घूर्णयन्तं करनिकरसतैः दिव्यसिंहं नमामि। इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीशशाश्वतशरण्यभवाब्धिपोत लक्ष्मीनृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारदावदहनाकुलभीकरोरु ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास। सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसर्पविषदिग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्मशाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनं पततो दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां। प्रह्लादखेदपरिहारकृतावतार लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरार्दितस्य आर्तस्य मत्सरनिदाघसुदुःखितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम्। एकाकिनं परवशं चकितं दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभसुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्यकेशव जनार्दन वासुदेव लक्ष्मीनृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयपद्मचिह्नं लक्ष्मीनृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासादि भागवत पुङ्गव हृन्निवास। भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। ये तत्पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीशङ्करभगवत्पूज्यपादविरचितं लक्ष्मीनृसिंहकरुणारसस्तोत्रम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्रभोगमणिरञ्जित पुण्यमूर्ते योगेश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रवरादितस्य आर्तस्य मत्सरनिदाघनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपणा पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाल नक्रग्रहग्रसननिग्रहविग्रहस्य व्यग्रस्य रागरसनोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्म शाखाशतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसर्पघनवक्त्रभयोग्रतीव्र दंष्ट्राकरालविषदग्धविनष्टमूर्ते। नागारिवाहनसुधाब्धिनिवास शौरे। लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारदावदहनातुरभीकरोरो ज्वालावलीभिरतिदग्धतनूरहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रजशोपमस्य प्रोत्कण्डितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पिष्टवर्मवपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैः प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। लक्ष्मीपदे कमलनाभसुरेश विष्णो वैकुण्ठकृष्ण मधुसूदन विश्वरूप ब्रह्मण्यकेशव जनार्दन चक्रपाणे देवेश देहि कृपणस्य करावलम्बम्। लक्ष्मीनृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्।